स्वाध्यायः परमं तपः। नमो नमः। भाषाप्रवेशपुस्तकस्य द्वितीयभागस्य द्वितीये पाठे अहं धीरेन्द्रः मिश्रा भवतां हार्दं स्वागतं करोमि। प्रियछात्राः, अद्य वयं परिचयः इति पाठं पठिष्यामः। तर्हि आगच्छन्तु, अत्र हलन्तपुल्लिङ्गशब्दानां प्रथमा विभक्तिः इत्यस्मिन् विषये पठामः। एतत् सम्भाषणम् उच्चैः पठत अवगच्छत च। विश्वजीत्, नमस्कारः। गोस्वामी, नमस्कारः। भवतः शुभनाम किम्? मम नाम विश्वजीत्। भवतः नाम किम्? गोस्वामी, अहं हरिद्वारस्य निवासी अस्मि। भवान् किं करोति? अहं भिषक् अस्मि। सर्वकारीये चिकित्सालये सेवां करोमि। समीचीनम्। श्रीमन्, भवान् किं करोति? अहं वणिक् अस्मि। वाणिज्यं करोमि। कीदृशं वाणिज्यम्? एकः आपणः अस्ति। तत्र दैनन्दिनोपयोगीनि सर्वविधवस्तूनि विक्रीयन्ते। भवान् एकाकी एव आपणस्य व्यवस्थां निर्वहति किम्? नैव, तत्र उपविष्टः उपनेत्रधारी एषः श्वेतवस्त्रधारी च मम सुहृदौ। वयं त्रयः आपणस्य अंशभागिनः स्मः। सर्वे सम्भूय व्यवस्थां निर्वहामः। वाणिज्यं कथमस्ति? मम सुहृदौ परिश्रमिणौ, उत्साहिनौ, अनुभविनौ च स्तः। वयं त्रयः सम्भूय उत्तमजनसम्पर्कं रक्षामः। क्रेतृभिः सह स्नेहपूर्वकं व्यवहरामः। वाणिज्यक्षेत्रे अनुभवीनां वणिजां सहयोगं स्वीकुर्मः। एतेन अस्माकं वाणिज्यं सम्यक् एव प्रवर्तते। श्रीमन्, भवान् कदाचित् अस्माकं चिकित्सालयम् आगच्छतु। तत्र अहं निर्धनानां निःशुल्कं चिकित्सां करोमि। तद्दृष्ट्वा भवान् सन्तुष्टः भवेत्। अवश्यम्। अस्माकमपि कश्चन अनाथालयः अस्ति, यत्र 50 जनानां भोजनव्यवस्था कल्पिता अस्ति। एवं दैवप्रेरणया समाजसेवाम् अपि कुर्मः। भवानपि द्रष्टुम् आगन्तुम् अर्हति। अवश्यम् आगमिष्यामि। भवतः परिचयं प्राप्य मम महान् सन्तोषः जातः। भवान् अस्ति अनुभवशाली वणिक्, आदर्श समाजसेवी च। अयं मम पत्रसङ्केतः। कदाचित् मम गृहम् आगच्छतु भवान्। धन्यवादः। अस्तु महोदय, मम अवतरणस्थानकम् आगतम्। अहम् अवतरामि। पुनर्मिलाव। वयं द्वितीये पाठे हलन्त पुल्लिङ्ग शब्दानां विषये
पठितवन्तः। अस्माकं पाठस्य पश्चात् एकं कोष्ठकं प्रदत्तम् अस्ति। वयं तान् शब्दान् पठामः। सावधानं पठत अवगच्छत च। भाषाप्रवेशस्य प्रथमभागे वयं समाजः, आपणः, अनाथालयः इत्येतादृशान् पुल्लिङ्गशब्दान्, व्यवस्था, चिकित्सा, प्रेरणा इत्येतादृशान् स्त्रीलिङ्गशब्दान्, वाणिज्यं, स्थानकम् इत्येतादृशान् नपुंसकलिङ्गशब्दान् च ज्ञातवन्तः। अस्मिन् द्वितीयभागे अन्यविधानामपि शब्दानां परिचयं प्राप्नुमः। समाजः इति शब्दस्य वर्णक्रमः एवम् अस्ति। वयं पश्यामः। स हलन्त वत्ता आ वत्ता म हलन्त वत्ता आ वत्ता ज हलन्त वत्ता आ वत्ता विसर्ग एतेषां शब्दानां मेलनं कुर्मः तदा समाजः इति रूपं भवति। वयम् अन्येषामपि शब्दानां वर्णक्रमं पश्यामः। मित्राणि, वत्ता अर्थात् प्लस, तद्वयम् अवधानं कुर्मः। तद्वयं ध्याने स्थापयामः। कविः, तर्हि एषः शब्दः कः? इकारान्त पुल्लिङ्ग शब्दः कविः शब्दः अस्ति। इकारान्त पुल्लिङ्ग कवि शब्दः। तर्हि तस्य रूपं कथं सिद्धं भवति पश्यामः। क हलन्त वत्ता आ वत्ता व हलन्त वत्ता इ वत्ता विसर्गः एतेषां मेलनं कुर्मः चेत् कविः इति रूपं सिद्धं भवति। अग्रे पश्यामः। गुरुः ग हलन्त वत्ता उ वत्ता र हलन्त वत्ता उ वत्ता विसर्गः सर्वेषां मेलनं कुर्मः चेत् गुरुः इति रूपं सिद्धं भवति। तथैव अस्ति ललिता शब्दः। आकारान्त स्त्रीलिङ्ग ललिता शब्दः, यथा रमा तथा ललिता। पश्यामः कथम् एतस्य वर्णक्रमः अस्ति। ल हलन्त वत्ता आ वत्ता ल हलन्त वत्ता इ वत्ता त हलन्त वत्ता आ। सर्वेषां मेलनं कुर्मः चेत् ललिता इति रूपम्। भगिनी शब्दः। दीर्घ ईकारान्त स्त्रीलिङ्ग शब्दः भगिनी शब्दः। अत्र कथं भवति पश्यामः। भ हलन्त वत्ता आ वत्ता ग हलन्त वत्ता इ वत्ता न हलन्त वत्ता दीर्घ ई। सर्वेषां शब्दानां मेलनं कुर्मः भगिनी इति रूपं सिद्धं भवति।
पिता ऋकारान्त पुल्लिंग शब्दः ऋकारान्त पुल्लिंग पितृशब्दः पहलन्त वत्ता ई वत्ता तहलन्त वत्ता आ मेलनं कुर्मः पिता इति रूपं सिद्धं भवति। वनम् अकारान्त नपुंसक लिंग शब्दः वनं शब्दः। तर्हि कथं भवति पश्यामः। वहलन्त वत्ता आ वत्ता न हलन्त वत्ता आ वत्ता म हलन्त मेलनं कुर्मः वनम् इति रूपं सिद्धं भवति। नगरम् अकारान्त नपुंसकलिङ्ग शब्दः नगरम् कथं भवति। न हलन्त वत्ता आ वत्ता गहलन्त वत्ता रहलन्त वत्ता रहलन्त वत्ता आ वत्ता महलन्त मेलनं कुर्मः नगरम् इति रूपं भवति। तर्हि अत्र वयं यत् पठितवन्तः ते सर्वेपि अजन्तशब्दाः। इदानीम् अस्माभिः पुल्लिङ्गशब्दस्य हलन्तशब्दानां विषये पठनीयम् अस्ति। अग्रे हलन्तशब्दानां विषये पठामः। समाजः इति प्रथमाविभक्तेः एकवचनरूपम्। शब्दस्य मूलं तु समाज इति प्रातिपदिकम्। एवमेव कविः इति प्रथमाविभक्तेः एकवचनरूपम्। शब्दस्य मूलं तु कवि इति प्रातिपदिकम्। अस्माकं पुस्तके कोष्ठकं प्रदत्तमस्ति। वयं कोष्ठके ये शब्दाः प्रदत्ताः सन्ति तान् वयं पठामः। अग्रे लिखितानां शब्दानां प्रातिपदिकं प्रथमाविभक्तेः एकवचनरूपं च सावधानतया परिशीलयत। पश्यामः प्रातिपदिकं रूपं किं भवति एवं प्रथमाविभक्तेः एकवचनरूपं किमस्ति वयं पठामः। समाज इति प्रातिपदिक शब्दः अस्ति। प्रथमाविभक्तेः तस्य रूपं भवति समाजः। कवि शब्दः प्रातिपदिकं तस्य प्रथमाविभक्तेः एकवचनरूपं भवति कविः। गुरु इति शब्दः प्रातिपदिकं प्रथमाविभक्तेः एकवचनरूपं गुरुः। ललिता इति प्रातिपदिकं रूपं ललिता इति प्रथमाविभक्तेः एकवचनरूपं। भगिनी शब्दः प्रातिपदिकं रूपं। भगिनी प्रथमाविभक्तेः अपि एकवचनरूपं भगिनी इति भवति। पितृशब्दः प्रातिपदिकं रूपं पिता इति प्रथमाविभक्तेः एकवचनरूपं वर्तते। वनशब्दः प्रातिपदिकं वनं प्रथमाविभक्तेः एकवचनरूपं वनम् इति रूपं भवति। नगरशब्दः प्रातिपदिकं रूपं वर्तते। नगरं प्रथमाविभक्तेः एकवचनं रूपं भवति। तर्हि प्रथमाविभक्तेः एकवचनरूपमपि भवति, द्विवचने अपि भवति, बहुवचने अपि भवति। यथा कविः एकवचनं,
कवि द्विवचनं, कवयः बहुवचनं। तथैव अन्येषां शब्दानामपि सप्तसु विभक्तिषु रूपाणि प्रचलन्ति। वयं प्रातिपदिकस्य अन्ते यः वर्णः अस्ति शब्दः तदन्तः भवति। अर्थात् मूलं प्रातिपदिकं रूपं, तस्य अन्ते यः शब्दः भवति तदेव रूपं प्रातिपदिकं। तदेव तेन एव माध्यमेन तस्य शब्दस्य परिचयः भवति। उदाहरणं पश्यामः। यथा रामः अथवा यथा राम इति प्रातिपदिकं रूपं। तर्हि अत्र शब्दस्य विभाजनं कुर्मः। तर्हि र हलन्त वत्ता आ वत्ता मा हलन्त वत्ता आ। अन्तिमवर्णः कः अस्ति? अन्तिमवर्णः आ अस्ति। अतः रामशब्दः अकारान्तः शब्दः। तथैव अस्ति द्वितीयं शब्दं पश्यामः। रवि। रवि इति प्रातिपदिकं। रविशब्दस्य शब्दविभाजनं कुर्मः। तर्हि र हलन्त वत्ता आ वत्ता व हलन्त वत्ता इ। अन्तिमवर्णः इ वर्तते। अन्तिमवर्णः इ वर्तते। तर्हि कथं रूपं भवति? तर्हि एषः शब्दः रविशब्दः इकारान्तः शब्दः अस्ति। अन्तिमे यः वर्णः आगच्छति तेन वर्णेन एव शब्दस्य परिचयः भवति। लता शब्दः। लता इति प्रातिपदिकं, तस्य शब्दस्य विभाजनं कुर्मः। तर्हि ल हलन्त वत्ता आ वत्ता त हलन्त वत्ता आ। अन्तिमवर्णः आ इति आगच्छति। तर्हि लता शब्दः आकारान्त स्त्रीलिङ्ग शब्दः अस्ति। भगिनी शब्दस्य विभाजनं कुर्मः। तर्हि भ हलन्त वत्ता आ वत्ता ग हलन्त वत्ता इ वत्ता न हलन्त वत्ता इ। अन्तिमवर्णः इ इति आगच्छति। तर्हि भगिनी शब्दः दीर्घ ईकारान्तः शब्दः। पितृशब्दः। पितृ इति प्रातिपदिकं रूपं। पितृशब्दस्य विभाजनं कुर्मः। तर्हि प हलन्त वत्ता इ वत्ता त हलन्त वत्ता रि। अन्तिमवर्णः रि इति आगच्छति। तर्हि एषः शब्दः ऋकारान्तः शब्दः अस्ति। तर्हि मित्राणि, भवन्तः अपि रामः, बालकः, कृष्णः, मित्रं, सखी, लता, रमा, लक्ष्मी एतेषां शब्दानां प्रातिपदिकं रूपं स्वीकृत्य प्रतिशब्दस्य विभाजनं कुर्वन्तु। तर्हि मूलशब्दः कः अस्ति इति भवन्तः ज्ञास्यन्ति। वयम् इदानीं शब्दानां विभाजनं कथं भवति तद्वयं पठितवन्तः। इदानीं वयम् अस्माकं पाठस्य यः प्रथमः अभ्यासः अस्ति, वयं प्रथमम् अभ्यासं पठामः। आगच्छन्तु। एतेषां प्रातिपदिकानां वर्णक्रमं लिखित्वा
अन्तनिर्णयं कुरुत। अर्थात अत्र ये शब्दाः प्रदत्ताः सन्ति, वयं ते शब्दाः तेषां शब्दानाम् अन्ते किम् आगच्छति तद् अस्माभिः निर्णयः करणीयः अस्ति। वयं तस्य अभ्यासं कुर्मः। यथा उदाहरणं प्रदत्तमस्ति चन्द्र। चन्द्र इति प्रातिपदिकं रूपम्। अत्र एतस्य शब्दस्य विभाजनं भवति च हलन्त वत्ता आ वत्ता न हलन्त वत्ता द हलन्त वत्ता र हलन्त वत्ता आ हलन्त। तर्हि अन्तिमे किम् आगच्छति? आ आगच्छति। तर्हि अकारान्तः इति। द्वितीयम् उदाहरणं पश्यामः। मुख। तर्हि एतस्य कथं भविष्यति विभाजनं? म हलन्त वत्ता उ वत्ता ख हलन्त वत्ता आ। अन्तिमे किम् आगच्छति? आ आगच्छति। तर्हि अकारान्तः शब्दः। हरिशब्दः। हरिशब्दस्य विभाजनं कुर्मः। तर्हि ह हलन्त वत्ता आ वत्ता र वत्ता इ। अन्तिमे इकारः अस्ति, अतः इकारान्तः शब्दः। अग्रिमे उदाहरणे अस्ति गिरिशब्दः। तर्हि गिरिशब्दस्य कथं विभाजनं भवति पश्यामः। ग हलन्त वत्ता इ वत्ता र वत्ता इ। अन्तिमे इकारान्तः अस्ति, अतः इकारान्तः शब्दः। विधिशब्दः। विधिशब्दस्य विभाजनं कुर्मः। व हलन्त वत्ता इ वत्ता ध वत्ता इ। अन्तिमे इकारः अस्ति, अतः इकारान्तः शब्दः। अग्रे पश्यामः। भानु शब्दस्य विभाजनं कथं भवति? भ हलन्त वत्ता आ वत्ता न हलन्त वत्ता उ। तर्हि अन्तिमे उकारः अस्ति, अतः उकारान्तः शब्दः। वायुशब्दः। तर्हि विभाजनं कुर्मः। व हलन्त वत्ता आ वत्ता य वत्ता उ। अन्तिमे उकारः अस्ति, अतः उकारान्तः शब्दः। पितृशब्दः। विभाजनं कुर्मः। प हलन्त वत्ता इ वत्ता त हलन्त वत्ता रि। अन्तिमे ऋकारः आगच्छति, अतः ऋकारान्तः शब्दः। अम्बा शब्दः। अम्बा शब्दस्य विभाजनं पश्यामः। अ वत्ता म हलन्त वत्ता ब हलन्त वत्ता आ। आकारान्तः। अन्तिमे आ अस्ति, दीर्घ आ। तर्हि आकारान्तः शब्दः। विनीता। विनीता शब्दं पश्यामः। व हलन्त वत्ता इ वत्ता न हलन्त वत्ता इ वत्ता त हलन्त वत्ता आ। अन्तिमे आ अस्ति, अतः आकारान्तः शब्दः। वाणी शब्दः। वाणी शब्दः। विभाजनं कुर्मः।
व हलन्त वत्ता आ वत्ता ण हलन्त वत्ता ई। अन्तिमे दीर्घ इकारः आगच्छति, अतः ईकारान्तः शब्दः। पत्नी शब्दः। पत्नी शब्दस्य विभाजनं कुर्मः। प हलन्त वत्ता आ वत्ता त हलन्त वत्ता न हलन्त वत्ता ई। अन्तिमे दीर्घ इकारः अस्ति, अतः ईकारान्तः शब्दः। मातृशब्दः। मातृशब्दस्य विभाजनं कुर्मः। म हलन्त वत्ता आ वत्ता त हलन्त वत्ता रि। अन्तिमे ऋकारः आगच्छति, तर्हि किं रूपं भवति? ऋकारान्तः शब्दः। अग्रे अस्ति श्वश्रुशब्दः। श्वश्रुशब्दस्य कथं भवति? स हलन्त वत्ता व हलन्त वत्ता आ वत्ता स हलन्त वत्ता रि। अन्तिमे ऋकारः अस्ति, अतः ऋकारान्तः शब्दः। कार्यकर्तृ शब्दः। प्रातिपदिकं कार्यकर्त्री। तर्हि कार्यकर्तृ शब्दस्य विभाजनं पश्यामः। क हलन्त वत्ता आ वत्ता र हलन्त वत्ता य हलन्त वत्ता आ वत्ता क हलन्त वत्ता आ वत्ता र हलन्त वत्ता त हलन्त वत्ता वत्ता रि। तर्हि अन्तिमे ऋकारः अस्ति, अतः ऋकारान्तः शब्दः। फलशब्दः। फलशब्दस्य विभाजनं कुर्मः। फ हलन्त वत्ता आ वत्ता ल हलन्त वत्ता आ। अन्तिमे अकारान्तः। अकारः अस्ति, अतः अकारान्तः फलशब्दः। पुष्प। पुष्पशब्दस्य विभाजनं कुर्मः। प हलन्त वत्ता उ हलन्त वत्ता श हलन्त वत्ता प हलन्त वत्ता आ। तर्हि अन्तिमे आ आगच्छति, अतः अकारान्तः शब्दः। दधि शब्दः। विभाजनं कुर्मः। द हलन्त वत्ता आ वत्ता ध हलन्त वत्ता इ। इकारान्तः शब्दः। अन्तिमे इ आगच्छति, इकारः आगच्छति, अतः इकारान्तः शब्दः। वारि शब्दः। तर्हि कथं भवति? व हलन्त वत्ता आ वत्ता र हलन्त वत्ता इ। अन्तिमे इकारः अस्ति, अतः इकारान्तः शब्दः। तर्हि भवन्तः इतोपि अन्यान् शब्दान् स्वीकुर्वन्तु, तेषां शब्दानां विभाजनं कुर्वन्तु। अग्रे पश्यामः। एतेषु सर्वेषु शब्देषु अन्तिमः वर्णः स्वरः, यथा आ इ उ ऊ रे रे ए ऐ ओ औ एव अस्ति। तर्हि स्वर अक्षराणाम् अच इति नाम। अच इति एकः प्रत्याहारः अस्ति। अच प्रत्याहारे सर्वेपि स्वराः आगच्छन्ति, अतः एते सर्वे शब्दाः अजन्ताः। अजन्ताः अर्थात् अन्तिमे स्वरः आगच्छति, अतः अजन्तशब्दाः सन्ति। अन्तिमे स्वरादि
अक्षराणि आगच्छन्ति अतः अजन्तशब्दाः इति कथ्यन्ते। सूत्रमस्ति अच अन्ते यस्य सः अजन्तः। अच अर्थात आ इ उ ऊ रे रे ए ऐ ओ औ एते अच प्रत्यहारे आगच्छन्ति। तर्हि अच यस्य अन्ते सः अजन्तः। अस्मिन् पाठे अस्माभिः पठिताः शब्दाः एतादृशाः सन्ति। अर्थात वयम् अस्माकं द्वितीयं पाठं पठितवन्तः। तत्र कतिचन शब्दाः आगताः। तर्हि ते कथं सन्ति? भिषक्, वणिक्, एकाकी, विश्वजित्, गोस्वामी, निवासी, श्वेतवस्त्रधारी, महान्, समाजसेवी, उत्साही। एतेषां प्रातिपदिकं वर्णक्रमः च एवं भवति। तर्हि कथं भवति वयं पश्यामः। भिषक् शब्दः, भिषक् शब्दः तस्य प्रातिपदिकम् अस्ति भिषज्। तर्हि भिषज् शब्दस्य विभाजनं कथं भविष्यति? भ हलन्त वत्ता इ वत्ता श वत्ता आ भिषक् शब्दः। प्रातिपदिकं रूपं भिषज्। भिषज् शब्दस्य विभाजनं पश्यामः। भ हलन्त वत्ता इ वत्ता श हलन्त वत्ता आ वत्ता ज हलन्त। अग्रिमः शब्दः वणिक्। प्रातिपदिकं रूपं वणिज्। तर्हि वणिज् शब्दस्य विभाजनं कुर्मः। व हलन्त वत्ता आ वत्ता ण हलन्त वत्ता इ वत्ता ज हलन्त। अग्रे पश्यामः एकाकी। प्रातिपदिकं रूपं एकाकिन्। ए वत्ता क हलन्त वत्ता आ वत्ता क हलन्त वत्ता इ वत्ता न हलन्त। अग्रिमः शब्दः विश्वजित्। प्रातिपदिकं रूपं विश्वजित्। व हलन्त वत्ता इ वत्ता श हलन्त वत्ता व हलन्त वत्ता आ वत्ता ज हलन्त वत्ता इ वत्ता त हलन्त। गोस्वामी। अस्माकं पाठे एषः शब्दः आगतः अस्ति। तर्हि गोस्वामी तस्य प्रातिपदिकं रूपं गोस्वामिन्। पश्यामः विभाजनं कथं भवति। ग हलन्त वत्ता ओ वत्ता सा हलन्त वत्ता व हलन्त वत्ता आ वत्ता म हलन्त वत्ता इ वत्ता न हलन्त। अग्रे पश्यामः निवासी। एषः अपि शब्दः पाठे आगतः अस्ति। मूलप्रातिपदिकं रूपं निवासिन्। निवासिन् शब्दस्य विभाजनं कथं भवति? कुर्मः विभाजनं शब्दस्य। न हलन्त वत्ता इ वत्ता व हलन्त वत्ता आ वत्ता सा हलन्त वत्ता इ वत्ता न हलन्त। अग्रिमः शब्दः महान्। तस्य प्रातिपदिकं महत् शब्दः। महत् शब्दस्य विभाजनं पश्यामः। म हलन्त वत्ता आ वत्ता ह हलन्त वत्ता
आ वत्ता त हलन्त। महत् इति रूपम्। समाजसेवी प्रातिपदिकं रूपं समाजसेविन्। कथं विभाजनं भवति पश्यामः। स हलन्त वत्ता आ वत्ता म हलन्त वत्ता आ वत्ता ज हलन्त वत्ता आ वत्ता स हलन्त वत्ता ए वत्ता व हलन्त वत्ता इ वत्ता न हलन्त। अग्रिमः शब्दः उत्साही। एषः अपि शब्दः पाठे आगतः अस्ति। तर्हि प्रातिपदिकं रूपम् उत्साहिन्। उ वत्ता त हलन्त वत्ता स हलन्त वत्ता आ वत्ता ह हलन्त वत्ता इ वत्ता न हलन्त। तर्हि एतेषु सर्वेषु शब्देषु अन्तिमः वर्णः व्यञ्जनम् एव अस्ति। व्यञ्जनम् अर्थात् क ख ग घ च छ इत्यादयः। व्यञ्जन अक्षराणां हल इति नाम। यथा वयम् अच प्रत्ययहारं पठितवन्तः, तर्हि अच इति स्वराः, हल इति व्यञ्जनानि। अतः एते सर्वे शब्दाः हलन्ताः शब्दाः। यथा पूर्वं वयं पठितवन्तः, अच अन्ते यस्य सः अजन्तः, अतः तदेव सूत्रम्। हल अन्ते यस्य सः हलन्तः। हलन्तः अर्थात् व्यञ्जनवर्णाः यस्य अन्ते भवन्ति ते हलन्तशब्दाः कथ्यन्ते। अवधेयम्। अस्माकं पाठ्यपुस्तके अवधेयम् इति प्रदत्तम् अस्ति। अवधेयम् अर्थात् अत्र ध्यानं यच्छतु। हलन्तशब्दानां बहुवचनरूपं दृष्ट्वापि अन्तनिर्धारणं कर्तुं शक्नुमः। अर्थात् हलन्तशब्दस्य यत् प्रथमाविभक्तौ बहुवचनरूपं भवति, वर्णं दृष्ट्वा तद् आधारेण वयम् अन्तनिर्णयं कर्तुं शक्नुमः। यथा उदाहरणं पश्यामः, भिषज्। भिषज् इति प्रातिपदिकं रूपं, तस्य एकवचनम् प्रथमाविभक्तौ एकवचने रूपं भवति भिषक्। तर्हि भिषक् तस्य बहुवचनरूपं भवति भिषजः। तर्हि अन्तिमे जकारः अस्ति, अतः जकारान्तः शब्दः। विश्वजित् प्रातिपदिकं रूपं विश्वजित्, तस्य एकवचने रूपं भवति विश्वजित्, तस्य बहुवचनरूपं भवति प्रथमाविभक्तौ विश्वजीतः। तर्हि अन्तिमे तकारः अस्ति, अतः तकारान्तः शब्दः। सुहृद प्रातिपदिकं रूपं, तस्य एकवचनं भवति सुहृत्, बहुवचनरूपं भवति सुहृदः। तर्हि अन्तिमे दकारः वर्तते, अतः एषः शब्दः दकारान्तः शब्दः। एकाकिन् इति प्रातिपदिकं रूपं, प्रथमाविभक्तौ एकवचने एकाकी, बहुवचने एकाकिनः। तर्हि अन्तिमे नकारः अस्ति, अतः नकारान्तः शब्दः। द्वितीयम् अभ्यासं पठामः। द्वितीयः अभ्यासः। अधः पदरञ्जिन्यां केचन हलन्तशब्दाः निहिताः सन्ति, तान् एकत्र कुरुत। अत्र पदरञ्जनी प्रदत्ता अस्ति। अस्माकं पुस्तके अपि अस्ति पदरञ्जनी। तर्हि पदरञ्जिन्यां केचन हलन्तशब्दाः सन्ति, वयम्
अन्वेषणं कृत्वा अत्र लिखामः। यथा भिषक, उपनेत्रधारी, उत्साहिनौ, अनुभवशाली, वणिक, शुभनाम, आदर्श, समाजसेवी, श्वेतवस्त्रधारी, विश्वजीत, अंशभागिनः, परिश्रमिणौ, गोस्वामी, सुहृदौ, श्रीमन्, महान्। तर्हि एतया रीत्या बहवः हलन्तशब्दानां निर्माणं भवन्ति। भवन्तः इतोपि नूतनानां शब्दानाम् अन्वेषणं कुर्वन्तु। अग्रे पठामः तृतीयः अभ्यासः। हलन्त पुल्लिङ्गशब्दानां प्रथमा विभक्तिरूपाणि उदाहरणे दर्शितानि सन्ति। उदाहरणाधारेण अन्येषां शब्दानां प्रथमा विभक्तिरूपाणि लिखत। तर्हि अत्र हलन्तशब्दानां प्रातिपदिकं रूपं प्रदत्तमस्ति। अस्माभिः एकवचनम्, अस्माभिः रूपस्य एकवचनं, द्विवचनं, बहुवचनं लेखनीयम् अस्ति। तर्हि आगच्छन्तु पठामः। प्रातिपदिकं रूपं सुहृद, एकवचने भवति सुहृत्, द्विवचने सुहृदौ, बहुवचने सुहृदः। वणिज शब्दः, एकवचने वणिक्, द्विवचने वणिजौ, बहुवचने वणिजः। अग्रे अस्ति ऋत्विज शब्दः, एकवचने भवति ऋत्विक्, द्विवचने भवति ऋत्विकौ, बहुवचने भवति ऋत्विजः। अग्रे अस्ति रणजित्, एकवचने भवति रणजित्, द्विवचने रणजितौ, बहुवचने रणजितः। अधिकारिन् शब्दः, एकवचने अधिकारी, द्विवचने अधिकारिणौ, बहुवचने अधिकारिणः। अग्रिमः शब्दः विद्यार्थिन्, विद्यार्थी एकवचनं, विद्यार्थिनौ द्विवचनं, विद्यार्थिनः बहुवचनं। ज्ञानिन्, ज्ञानिन् शब्दः, एकवचने ज्ञानी, द्विवचने ज्ञानिनौ, बहुवचने ज्ञानिनः। ज्ञानवत्, एकवचने ज्ञानवान्, द्विवचने ज्ञानवन्तौ, बहुवचने ज्ञानवन्तः। पथिन् शब्दः, एकवचने पन्थाः, द्विवचने पन्थानौ, बहुवचने पन्थानः। प्रियछात्राः, भवन्तः इतोपि अन्ये शब्दाः अस्माकं पुस्तके सन्ति, यथा गोस्वामी, निवासी, महान्, समाजसेवी। तर्हि एतेषां शब्दानाम् एकवचने किं रूपं भवति, द्विवचने किं रूपं भवति, बहुवचने किं रूपं भवति, भवन्तः अभ्यासं कुर्वन्तु, संस्कृतं पठन्तु। अग्रिमम् अभ्यासं पश्यामः। एतत् सुभाषितं सावधानतया उच्चैः पठत।
पापान्निवारयति योजयते हिताय गुह्यं निगूहति गुणान् प्रकटीकरोति आपद्गतं च न जहाति ददाति काले सन्मित्रलक्षणमिदं प्रवदन्ति सन्तः। तर्हि अत्र प्रियमित्रस्य लक्षणानि प्रदत्तानि सन्ति। प्रियमित्रं कीदृशं भवेत् तर्हि तस्य लक्षणं दत्तम् अस्ति। कोष्ठके सुहृदः लक्षणानि संगृहीतानि सन्ति। तानि उपयुज्य उदाहरणानुसारं सुहृदशब्दस्य प्रथमा विभक्तिरूपयुक्तानि वाक्यानि लिखत। अत्र पुस्तके कोष्ठकं प्रदत्तमस्ति। अस्माभिः कोष्ठकस्य प्रयोगं कृत्वा वाक्यनिर्माणं करणीयम् अस्ति। वाक्यानां निर्माणं कुर्मः। यथा एकवचने सुहृत् पापात् निवारयति, तर्हि तस्य बहुवचनं किं भवति? सुहृदः पापात् निवारयन्ति। अग्रे अस्ति सुहृत् हिताय योजयति। सुहृदः हिताय योजयन्ति। अग्रे गुह्यां निगूहति, तर्हि एकवचने किं रूपं भवति? सुहृत् गुह्यां निगूहति। बहुवचने भवति सुहृदः गुह्यां निगूहन्ति। एकवचने भवति सुहृत् गुणान् प्रकटीकरोति। बहुवचने भवति सुहृदः गुणान् प्रकटीकरोति। आपद्गतं न जहाति। एकवचने वाक्यं भवति सुहृत् आपद्गतं न जहाति। बहुवचने भवति सुहृदः आपद्गतं न जहाति। काले ददाति। एकवचने वाक्यं भविष्यति सुहृत् काले ददाति। बहुवचने रूपं भविष्यति सुहृदः काले ददति। अग्रिमम् अभ्यासं पश्यामः। एतं श्लोकं सावधानतया उच्चैः पठत। नागुणे गुणिनं वेत्ति गुणी गुणिषु मत्सरी गुणी च गुणरागी च विरलः सरलो जनः। एतत् सुभाषितं वर्तते। श्लोके स्थूलाक्षरैः लिखितान् शब्दान् अधः लिखत। अत्र श्लोके स्थूलाक्षरैः लिखितम् अस्ति यथा नागुणी गुणी, तर्हि एतान् शब्दान् वयं क्रमेण अधः लिखामः। तर्हि कथमस्ति? नगुणी गुणी मत्सरी गुणी गुणरागी। अग्रिमः अभ्यासः। श्लोकस्य आधारेण प्रश्नानाम् उत्तराणि लिखत। अत्र यत् उपरि श्लोकः अस्ति तस्य श्लोकस्य आधारेण अस्माभिः प्रश्नानाम् उत्तरं लेखनीयम् अस्ति। प्रथमः प्रश्नः गुणिनं कः न वेत्ति? प्रथमः प्रश्नः गुणिनं कः न वेत्ति? उत्तरमस्ति गुणिनं नागुणी न वेत्ति। द्वितीयः प्रश्नः गुणी गुणिषु कीदृशः भवति? उत्तरमस्ति गुणी गुणिषु मत्सरी भवति। तृतीयः प्रश्नः कीदृशः जनः विरलः सरलश्च भवति? उत्तरमस्ति गुणी गुणरागी च विरलः सरलश्च भवति।
तर्हि अत्र अस्माकं पाठस्य अभ्यासः पूर्णः भवति। पाठस्य अन्ते एका सूक्तिः वर्तते। सूक्तिं पठामः। महाजनो येन गतः स पन्थाः। अर्थात ये श्रेष्ठ जनाः भवन्ति, साधुपुरुषाः भवन्ति, उत्तमाः जनाः भवन्ति, ते यस्मिन् मार्गे गतवन्तः तस्मिन् मार्गे अस्माभिः गन्तव्यः। अर्थात अत्र सूक्तेः आशयः अस्ति, महापुरुषाणां ये विचाराः सन्ति, चिन्तनम् अस्ति, तेन आधारेण एव अस्माभिः अस्माकं जीवनं पालनीयम्। अस्माकं जीवने तेषां विचाराणां सुभाषितस्य सूक्तेः आशयः अस्ति, ये श्रेष्ठजनाः भवन्ति, साधुपुरुषाः भवन्ति, तेषां यत् विचारः अस्ति, ते यत् मार्गं दर्शितवन्तः, तर्हि तेषां वाक्यानां विचाराणाम् अस्माभिः अनुकरणं करणीयम्। धन्यवादः।